विष्णु मङ्गलं पुण्डरीकाक्षो मङ्गलगरुडध्वजं माधवं माधव विष्णु माधव माधव हरि। स्मरन्ति साधव नित्यं सर्वकार्यं माधवं। श्रीमदपङ्कजविष्णुरङ्गर हरि वायुमहेन्द्रनळं चन्द्रभास्करवितबलवर्ण धर्माधिपराग्रह पद्मिनं नळकुबेरं स्मरकर चिन्तामणि कौस्तुभं स्वामी शक्तिधरतोलाङ्गलधरं कुर्वन्तु ते मङ्गलं। धेनुर्वत्सं प्रयुक्तां वृषभचतुरङ्गादक्षणवर्धं चन्नि भीमात्रिपुण्यङ्गुभाधिजनुपगणिकां पुष्पं महापतकः सद्यमन्सुरतवादधिमरोधं काञ्चनं शुक्लधान्यम् मुक्तामणिकलजां सुगपिकनुकुलं कुर्वन्तु ते मङ्गलं। गङ्गा सिन्धु सरस्वती जमुनां गोदावरी नर्मदा कावेरी सरजू महेन्द्र तनयां चर्मणे तुरेणुका क्षिप्रा भगवती महासुरनदी चित्रोत्पला गण्डकी पुण्य पुण्य जला समुद्र सहितं कुर्वन्तु ते मङ्गलम्। श्रीराम पुरुषोत्तमं नरहरि नारायण रक्षकं श्रीनाथं करुणानिधि ख्यातिपति योगेश्वर माधवं गोपीनाथं गजेन्द्रं मुख्यं करो कुर्वन्तु ते मङ्गलम्। ॐ आसनमन्त्रस्य अहं मेरुपृष्ठम्, आसनमन्त्रस्य अहं मेरुपृष्ठं ऋषिः उत्तरे छन्दः श्रीकुर्मे देवता मम आसने नियोगः वामे गुरुभ्यो नमः, मम गुरुभ्यो नमः, परात्पर गुरुणं परमेश्वरं दक्षिणे श्री गणेशाय नमः, अग्रे श्री दुर्गादेवी नमः, पृष्ठे क्षेत्रवर्ण अहम्। ॐ बुधश्री मन्त्रस्य शरीरात्मा ऋषिः पुरुष छन्द सत्यः देवता पुरुष बीजं प्रकृति शक्ति बुध सुधार्थे विनियोगः उत्तिष्ठन्तु तरुणः स्वरूपे उपकारका उपीनां विरोधनं पूजाकर्मं समाचरे अपसर्पं भूता भूता भूमिसुत्यादे भूता विघ्नं प्रकारस्ते नश्यन्तु शिवज्ञं राक्षसासं पिशाचास्तं बेताळास्तं सरीसृपम् अपसर्पं ते सर्वे पूजाकर्मं करोम्यहम्। ॐ सन्नदेवती मन्त्रस्य सिन्धुदीपऋषि गायत्री छन्दवर्ण देवता दळ सरस्वती नर्मदे सिन्धु सन्निधे कुरुक्षेत्रे गयाङ्गा प्रभास गङ्गाय नमः, यमुनाय नमः, गोदावरी शीतलमिवाय विद्महे ॐ चन्दनस्य महापुण्यं पवित्रं पावनासनम् अपदाहरते नित्यं लक्ष्मी वसति सर्वदा। ॐ मठमन्त्रस्य ब्रह्मारसे गायत्री छन्दवटरूपी ब्रह्मा विष्णु महेश्वरदत्ता मविष्णु मटुधारण्य ॐ श्लीं ह्लीं क्लीं बटुकाय नमः। अतसि कुसुमश्यामो पद्माख्यं वितवासं कदम्बमालिनं कृष्णं रायन्ति नास्ति दुर्गति। सर्वमङ्गलमाङ्गल्ये वृण्णे वरदो शुभो नारायण नमस्तुभ्यं सर्वकर्माणि गृहे। ॐ पूर्वे रक्षेतु गोविन्द आग्नाज्यं गरुडध्वजं वराहो दक्षिणे पातु नारसिंह तु नैऋते वरुणे केशवे रक्षे वायव्ये मधुसूदनम् उत्तरे श्रीधरे पातु ईशान्ये पातु वामन ऊर्ध्वे गोवर्धन रक्षे वासुदेव जगद्गुरु यज्ञश्चं पुरतो शङ्ख पृष्ठे चं सरसिंह वामपार्श्वे गदा रक्षे दक्षिणे चं सुदर्शन रक्षे उपेन्द्र आचार्यं ब्रह्माणं पातु वामन ऋग्वेदं अच्युते रक्षे यजुर्वेदं मधुख्यजं सामाकृष्ण तथा रक्षे तथर्वाण तु वामन यजमान सपत्नीकं पुण्डरीक्य क्षणवतु उपविष्टा च विप्रा तस्य तु रक्षतु शङ्कर रक्षाहीन तुजश्चर्वं तश्चर्वं तायताहरि रक्षाहीन तुज निष्फला भवे। ॐ नमः शुभं भवन्तु, शुभं भवन्तु, शुभं फलं भवन्तु। ॐ भूरसि भूमिरस्य ज्योतिरसि विश्वधान विश्वस्य भनुषधर्ति पृथिवीदक्षं पृथिवीदृहं पृथिवीमायं धान्यमसि धिनिर्देवानां धिनियज्ञं धिनियज्ञपति धिनुमायज्ञनम् अतिघ्रं महत्त्वं निषेधितम पुनरुज्जा सहस्राधिकरुधार प्रस्फुति पुनराविष्णुवरुणस्यन्तं नमसि वरुणस्य स्कम्भस्य जनिषं वरुणसरुद सदन्नसि वरुण सदनवासिनं गङ्गेश्चन्द्रमुनिश्चैवं गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जल संसन्निधे कुरु कुरुक्षेत्रे गया गङ्गा प्रभास पुष्करणीयतानि पुण्यतीर्थानि। गङ्गाय नमः, यमुनाय नमः, गोदावरी जलवाय विद्महे मीनरूपाय धीमहि तन्मोदलहं प्रचोदयात्। ॐ हिरण्यगर्भं समवर्तत्यागे बुधस्य जातं पतिरेकं नासि सदाधार पतिविद्यामूते मा कस्मिन् देवां भविष्यामि देवं हिरकं नीलकं चेति पद्मानन्दश्च मौक्तिकं प्रवालं च दिग्महे पञ्चरत्ननिशि हरे सर्वरत्नानां सर्वत्र जये जाओ सति देवस्ति पुरा अनेन महां सकलं नारायणी सप्तशम्। ओम नमः पूर्णाय पूर्णमहाय च नमः उद्धृतामामृतभ्यो नमः अभिगतं प्रविदगतं कृत्यभ्यो नमः गुरुदेव नमः गणितेभ्यो नमः गणितेभ्यो नमः अनितेभ्यो नमः जा फलानि जा फला अपुष्पा पुष्पाणि बृहस्पति प्रसुष्टां गन्धधराधरधर्ष्यं नित्यपुष्यं ग्रहीषेमि ईश्वरीं सर्वभूतानां त्वमेव प्रियं खण्डात् खण्डात् प्रोहन्ति पुरुषं पुरुषोस्परे इवानुपं सहस्रं शतनचां श्रियश्च ते लक्ष्मीश्च पत्नं घोरात्रं वर्षणक्षेत्राणि रूपवर्षणवाति स्वनिशानं वैशानं सर्वलोकं वैशानं सिन्दूरेवं प्रधानेषु भरासवितं प्रियं पठयन्ति जीवामृतस्य धारारसनवधि काष्ट्याबिन्दनं वै पुण्यमानः। ॐ कलशस्य मुखे रुद्र कण्ठे विष्णुपकीर्तितम् अधेस्तवन्दित ब्रह्मा मध्ये मातृगुणाश्रितं कुकेशैन सागरः सप्तं सप्तदीपा च मेदिनी उदरे सर्वतीर्थानि चिन्तयित्वं प्रभुजे अभिगतार्थं सिद्धार्थं पूजितार्थं सुरासुरं सर्वविघ्नं विनाशाय गणाधिपते नमः। नमो गणेशं विघ्नेशं गिरिजानन्दन प्रभु मम विघ्नं निहन्त्यासु सर्वसिद्धिप्रदो। ॐ श्रीमन्महागणाधिपते नमः। वाणी हिरण्यगर्भे नमः। लक्ष्मीनारायण नमः। उमा महेश्वराय नमः। सती पुरंदराय नमः। मातृपितृ नमः। ग्रामदेवताय नमः। स्थानदेवताय नमः। इष्टदेवताय नमः। कुलदेवताय नमः। सूर्यादि ग्रहबलं यदत्तं ग्रहं देवताय नमः। ॐ गणपति मन्त्रस्याहं प्रजापतिभ्यं ऋषे गायत्री छन्द गणपतिर्देवता गणपति पूजां गणवन्त्वं पुष्ट्याम नमः। गणपति हवामहे सर्जनिमं स्वाहां गृह्णन्तं मध्यमापौष प्रियवती अनामिकाभ्याहुं निधिनत्मं निधिपति हवामहे वसवं पूर्वसं गणेशाय प्रागसं नमो गणेशाय आसन नमः। नमो गणेशाय पादासन नमः। नमो गणेशाय पाद्य नमः। नमो गणेशाय गन्धं नमः। नमो गणेशाय सिन्दूर नमः। नमो गणेशाय दुर्गा वदराख्यतं पुष्पाणि वोषः। ॐ लम्बोदराय विद्महे वक्रतुण्डाय धीमहि तन्मोदय ॐ प्रचोदयात्। ॐ खर्वं स्थूलं गजेन्द्रवदनं लम्बोदरं सुन्दरं प्रस्यन्दन मधुबन्धालब्धं मधुकवल्लगण्डस्थलं दन्ताघात विजरितरे सिन्दूरं शोभाकरं वन्दे शैलसुतासुतं गणपति सिद्धिप्रदकामदहम्। ॐ वरुणस्यङ्कमनमसि वरुणस्य स्तम्भसदनिशं वरुणसरुतसदन्नसि वरुणसरुतसदनमङ्गृणायङ्गृणायङ्त्रागसं नं वरुणायङ्गासन नमः। नं वरुणायं परास नमः। नं वरुणायं पाद्य नमः। नं वरुणायं गन्धं नमः। नं वरुणायं सिंह नमः। नं वरुणायं दुर्वा वदराख्यतं पुष्पाणि स्वाहं बहुशतं। ॐ अकृशरसंवर्तमान दशमृतमृता च हिरण्यं सवितार्थं जाति भुवनानि प्रसङ्गादित्यैनं ब्रह्माहिनादित्यैनं ब्रह्मत्रागचं ऐतैनं ब्रह्मासन नमः। ऐतैनं परास नमः। ऐतैनं ब्रह्माद्य नमः। ऐतैनं धनवादित्यैनं ब्रह्म दुर्वा वदराख्यतं पुष्पाणि वौच। ॐ त्रत्तारविन्दं ममितारविन्दं हवे हवे सुमवसरमिन्द्रं हयामि शक्रं पुरुहूतमिन्द्रं स्वस्ति नमघं बलात्मिन्द्रम् इन्द्राय तस्य फलगृहाहि इन्द्राय तस्य फलगृहत्रागचं इन्द्राय तस्य फलगृह आसन नमः। इन्द्राय तस्य फलगृह पादासन नमः। इन्द्राय तस्य फलगृह पाद्यं नमः। इन्द्राय तस्य फलगृह गन्धं नमः। इन्द्राय तस्य फलगृह दुर्वा वदराख्यतं पुष्पाणि वौच। ॐ जग्रामदवरुण्ये जम्भ्राणासविन्द्रिये यादनस्य क्रूमा वैमिदं तद्वयं यामहे ग्रामदेवत्यं ग्रामदेवत्यं नमो ग्रामदेवत्यं आसन नमः। नमो ग्रामदेवत्यं पादासन नमः। नमो ग्रामदेवत्यं पाद्यं नमः। नमो ग्रामदेवत्यं दुर्वा वदराख्यतं पुष्पाणि वौच। ॐ नमः स्थानेश्वरि नमस्तोभ्यं रूपसख्यं प्रदायिनि धनकामो प्रदो देवी सदा मङ्गलकां ग्रामदेवत्यं दुर्वा वदराख्यतं पुष्पाणि स्वाहं वौच। ॐ आवाहनं स्वस्थापनं सनिध्यानं सनिरोधनं सकलीकरणं नमं धनं धनं धनमुद्रा महामुद्रा मुदिकरणः वनस्पति ॐ आवाहनं स्वस्थापनं सनिध्यानं सनिरोधनं सकलीकरणं नवं धनं धनं धनमुद्रा महामुद्रा नमः वृतं समागतं नारायणे रुद्रे अम्बिके भास्करे पंचदेवताय दीपं स्वाहा। शिवाय नमः। बंद करू मी। मामा बोलल्या.